संस्कृतभाषा माहात्म्यं वदामि। संस्कृतं नाम दैवी वाक्। संस्कृतभाषा इत्युक्ते ज्ञानमयी भाषा। ज्ञानं नाम ज्ञानं विज्ञानसहितं यद्गत्वा मोक्षसे शुभात् इति गीतायाम् अस्ति। भगवद्गीतायां गीताचार्यः उच्यते। तदनुसारं ज्ञानं नाम संस्कृतवाङ्मये ज्ञानं कथं लभ्यते। ज्ञानं नाम किं भवति? परब्रह्मतत्त्वज्ञानमेव ज्ञानमित्युच्यन्ते। परब्रह्मतत्त्वज्ञानम् एव ज्ञानमित्युच्यन्ते। अत्र संस्कृतवाङ्मये संस्कृतभाषा विषये परमाणु प्रारभ्य परमात्मपर्यन्तम् अमीबातः जनाभापर्यन्तं यदिरस्ति तत्सर्वं संस्कृतमयम् एव भवति।